हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य नवमं दिनं। सघोषोद्धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथ्वीं चैव तुमुलोऽभ्यनुनादयन्. Padachedah. So this is a closing shloka for all the Shankanada Varnanams. So Padachedah Saha Goshaha Dhartarashtrana Hridayani Vyadarayat Nabha Cha Prithvim Cha Eva Tumulaha Vyanunadayan अथवा अभ्यनुनादयन् उभयतापि शक्यते। एतावत् पर्यन्तं पाण्डवपक्षे शङ्काः पूरिताः, तेन शब्दः अपि जातः। अत्र सः शब्दः घोषः इति उच्यते। सः घोषः धार्तराष्ट्राणां हृदयानि व्यदारयत् इति एकं वाक्यम्। अत्र वस्तुतः अत्र क्रियापदं तु व्यदारयत् इति वाक्यम्। tear down is called व्यदारणम्. So व्यदारयत्, अत्र किं व्यदारयत्, अत्र कर्ता कः? सः घोषः एव अत्र कर्ता। अत्र पाण्डवपक्षे शङ्खनादेन यः घोषः जातः सः घोषः व्यदारयत्। अत्र सः घोषः तुमुलः अपि आसीत्। इट्स् वेरी नाइसी एंड वेरी घोरः घोषः आसीत्। अत्र कर्म किं भवति? अत्र धार्तराष्ट्राणां हृदयानि व्यदारयत्। अत्र धृतराष्ट्रस्य पुत्राणां हृदयानि व्यदारयत् इति अर्थः। अत्र पुनः अयं घोषः कीदृशः आसीत्? नभः पृथ्वीं च व्यनुनादयन्। अत्र नादयन् नाम नद शब्दस्य धातोः निच् प्रयोगः प्रेरणार्थे. It makes other thing to make sound. So anunadayan, to make sound after that, so basically echoing. Okay, and vi upasarga purvakena atra bahu adhika शब्दः वर्तते इति सूच्यते। अत्र प्रकर्षेण इत्यस्मिन् अर्थे अत्र वि उपसर्गः। अतः इट्स् अ वेरी हेवीली echoed sound between what? Nabha and Prithvim cha. So in the Nabha and Prithvi, the Nabha is Akashah, Akasham, Akashah va. Prithvi अत्र भूमिः। एतद्वयमपि नादं कृतवत् इति उच्यते। कथम्? अनेन तुमुलेन घोरेण घोषेण एतद्वयमपि पुनः शब्दम् अनुकृतवत् इति अत्र उच्यते। एतेन किं जातं? धार्तराष्ट्राणां हृदयानि अथवा धार्तराष्ट्राणां हृदयानां व्यदारणं जातम् इति उच्यते। सः सरलः एव अर्थः। अत्र विषयः अयमेव उच्यते। अत्र पूर्वतने श्लोके वस्तुतः 13 श्लोकः इति मन्ये, तत्र सः शब्दः तुमुलो अभवत् इति तत्र कौरवपक्षे यः शब्दः कृतः तत्र शब्दः इति उच्यते। परन्तु अत्र कृतः शङ्खनादः अत्र घोषः इति उच्यते। यतः अत्र बलमधिकम् अस्ति इति दर्शयितुम् अत्र घोषः इति शब्दः प्रयुक्तः इति केचन अत्र व्याख्यानेषु उक्तवन्तः। पुनः अत्र विशेषः कः अस्ति? अनन्तरम् अत्र विशेषः अत्र धार्तराष्ट्राणां हृदयानि इत्यत्र कश्चन विचारः दृश्यते। अत्र धार्तराष्ट्राणाम् इत्यनेन अत्र धार्तराष्ट्राः इत्युक्ते धृतराष्ट्रस्य पुत्राः, दुर्योधन पुनः तस्य अनुजाः, तेषां हृदयानि बलहीनानि आसन्, दृढहृदयाः न आसन् ते। अतः तेषां हृदयानि बलहीनानि आसन्, अतः तानि व्यदारयत् अयं शब्दः, अयं घोषः इति तत्र उच्यते। अत्र अन्ये ये आसन्, अत्र भीष्मः वा द्रोणः वा अन्ये ये आसन् ते दृढहृदयाः आसन्, तेषां किमपि न जातं। परन्तु धार्तराष्ट्राणां तु भयेन तत्र तादृश व्यदारणं जातम् इति अत्र केचन अत्र वदन्ति व्याख्यानेषु। So this actually completes one section of the first chapter. So overall the first chapter is full of story, out of which the first part of the first chapter is just the introduction and Yuddha Varnanam. So who are all there and how did they start the Yuddha? That is what described in the first 20 shlokas, 19 shlokas.
From 20 to the remaining shlokas are the second part of the first adhyaya. So where it slightly introduces the real problem of Arjuna. So probably in the next class we'll talk about them. Thank you for watching this video online. If you have any queries or feedback about this session or series, post them in the comment section below. If you like to join the live course, you can use the link given in the description to register for the course and ensure that you meet the prerequisites of the course. And if you like this video, please like and share this video with others. And dhanyavadaha vayam punaha milishyamah.